अथ श्रीरामभुजङ्गप्रयातस्तोत्रम् विशुद्धं परं सच्चिदानन्दरूपं गुणाधारमाधारहीनं वरेण्यं महान्तं विभान्तं गुहान्तं गुणान्तं सुकान्तं स्वयं धाम रामं प्रपद्ये शिवं नित्यमेकं विभुं तारकाख्यं सुखाकारमाकार शून्यं सुमान्यं महेशं कलेशं सुरेशं परेशं नरेशं निरीशं महिषं प्रपद्ये यदा वर्णयत्कर्णमूलेऽन्तकाले शिवो राम रामेति रामेति काशं तदेकं परं तारकब्रह्मरूपं भजेऽहं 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 महारत्नपीठे शुभे कल्पमूले सुखासीनमादित्यकोटिप्रकाशम् सदा जानकी लक्ष्मणोपेतमेकं सदा रामचन्द्रं भजेऽहं भजेऽहं क्वणद्रत्नमञ्जीरपादारविन्दं लसन्मेखलाचारु पीताम्बराढ्यं महारत्नहारोल्लसत्कौस्तुभाङ्गं नदश्चञ्चरीमञ्जरीलोलमालम् लसच्चन्द्रिकास्मेरशोणाधराभं समुद्यत्पतङ्गेन्दुकोटिप्रकाशम् नमद्ब्रह्मरुद्रादिकोटिरत्नस्फुरत्कान्तिनीराजनारादिताङ्घ्रिं पुरः प्राञ्जनीनाञ्जनेयादि भक्तान् स्वचिन्मुद्रया भद्रया बोधयन्तम् भजेऽहं भजेऽहं सदा रामचन्द्रं त्वदन्यं न मन्येन मन्येन मन्ये यदा मत्समीपं कृतान्तः समेत्य प्रचण्डप्रकोपैर्भटैर्विषयेन्मां तदा विष्करोषि त्वदीयं स्वरूपं सदा पत्प्रणाशं सकोदण्डबाणाम् निजे मानसे मन्दिरे सन्निधेहि प्रसीद प्रसीद प्रभो रामचन्द्र सौमित्रिणा केकयीनन्दनेन स्वशक्त्यानुभक्त्या च संसेव्यमाना स्वभक्ताग्रगण्यैः कपीशैर्महिषैः अनेकैरनेकैश्च राम प्रसीद नमस्ते नमोऽस्त्वीश राम प्रसीद प्रसादि प्रसादि प्रकाशं प्रभो माम् त्वमेवासि दैवं परं मे यदेकं सुचैतन्यमेतत्त्वदन्यं न मन्ये यतो भूतमेयं वियद्वायुतेजो जलोर्व्याधिकार्य चरं चाचरं च नमः सच्चिदानन्दरूपाय तस्मै नमो देवदेवाय रामाय तुभ्यं नमो जानकी जीवितेशाय तुभ्यं नमः पुण्डरीकाय ताक्षाय तुभ्यं नमो भक्तियुक्तानुरक्ताय तुभ्यं नमः पुण्यपुञ्जैकलभ्याय तुभ्यं नमो वेदवेद्याय चाध्याय पुंसे नमः सुन्दरायेन्दिरा वल्लभाय नमो विश्वकर्त्रे नमो विश्वहर्त्रे नमो विश्वभोक्त्रे नमो विश्वभद्रे नमो विश्वनेत्रे नमो विश्वजेत्रे नमो विश्वपित्रे नमो विश्वमात्रे नमस्ते नमस्ते समस्त प्रपंच प्रभोग प्रयोग प्रमाण प्रवीण मदीयं मनस्त्वं पदद्वन्द्वसेवां विधातुं प्रवृत्तं सुचैतन्यसिद्धैः
शिलापि त्वदङ्घ्रिक्षमासङ्गिरेण प्रसादाद्य चैतन्य माधत्त राम नरस्त्वत्पदद्वन्द्व सेवाविधानात् सुचैतन्यमेतेति किं चित्रमत्र पवित्रं चरित्रं विचित्रं त्वदीयं नराये स्मरन्त्यन्वहं रामचन्द्र भवन्तं भवान्तं भरन्तं भजन्तो लभन्ते कृतान्तं न पश्यन्त्यतोऽन्त्ये स पुण्यः स गण्यः शरण्यो ममायं नरो वेदयो देवचूडामणिं त्वम् सदाकारमेकं चिदानन्दरूपं मनोवागगम्यं परन्धाम राम प्रचण्डप्रतापप्रभावाभिभूत प्रभूतारिवीर प्रभो रामचन्द्र बलन्ते कथं वर्ण्यतेतीव बाल्ये यथोकण्डिचण्डीश कोदण्डदण्डम् दशग्रीवमुग्रं सुसपुत्रं समित्रं सरिद्दुर्गमध्यस्तरक्षो गणेशं भवन्तं विना राम वीरो नरो वासुरो वामरो वा जयेत्कस्त्रिलोक्यां सदा राम रामेति रामामृतन्ते सदा राममानन्द निःशन्दकन्धम् पिबन्तं नमन्तं सुदन्तं हसन्तं हनुमन्तमन्तर्भजेतं नितान्तं सदा राम रामेति रामामृतन्ते सदा राममानन्द निःशन्दकन्दं पिबन्नन्वहं नन्वहं नैव मृत्योः बिभेमि प्रसादा सदा दात्तवैव असीता समेतैरकोदण्डभूषैः असौमित्रिवन्द्यैर्चण्डप्रतापैः अलङ्केशकालैरसुग्रीवमित्रैः अरामाभिधेयैरलं दैवतैर्नः अवीरासनस्तैरचिन्मुद्रिकाढ्यैः अभक्ताञ्जनेयादि तत्त्वप्रकाशैः अमन्दारमूलैर्मन्दारमालैः आरामाभिधेयैरलन्दैवतैर्नः असिन्धुप्रकोपैरवन्द्यप्रतापैः अबन्धुप्रयारेण मन्दस्मिताढ्यैः अदण्डप्रवासैरखण्डप्रबोधैः अरामाभिधेयैरलन्दैवतैर्नः हरे राम सीतापते रावणारे खरारे मुरारे असुरारे परेति लपन्तं नयन्तं सदा कालमेवं समालोकयालो कयाशेषबन्धो नमस्ते सुमित्रा सुपुत्राभिवन्द्य नमस्ते सदा केकयी नन्दनेड्य नमस्ते सदा वानराधीशवन्द्य नमस्ते नमस्ते सदा रामचन्द्र प्रसीद प्रसीद प्रचण्ड प्रताप प्रसीद प्रसीद प्रचण्डारिकाला प्रसीद प्रसीद प्रपन्नानुकम्पिन् प्रसीद प्रसीद प्रभो रामचन्द्र भुजङ्गप्रयातं परं वेदसारं मुदा रामचन्द्रस्य भक्त्या च नित्यं पठन् सन्ततं चिन्तयन् स्वान्तरङ्गे स एव स्वयं रामचन्द्रः सधन्यः इति श्री शङ्कराचार्य विरचितं श्रीरामभुजङ्गप्रयातस्तोत्रं सम्पूर्णम्।